षष्ट्या ततो दुहितृभिः षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् सृजतः कुलौघान् दौहित्रसूनुरथ दौहित्रसूनुरथ तस्य स विश्वरूपः तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् त्वत्स्तोत्रवर्मितम् अजापयद् अजापयद् इन्द्रमाजौ इन्द्रमाजौ देवत्वदीयमहिमा देवत्वदीयमहिमा खलु सर्वजैत्रः खलु सर्वजैत्रः. Now again let us repeat. षष्ट्या ततो दुहितृभिः षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् सृजतः कुलौघान् दौहित्रसूनुरथ दौहित्रसूनुरथ तस्य स विश्वरूपः तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् त्वत्स्तोत्रवर्मितम् अजापयद् अजापयद् इन्द्रमाजौ इन्द्रमाजौ देवत्वदीयमहिमा देवत्वदीयमहिमा खलु सर्वजैत्रः खलु सर्वजैत्रः. Now let us sing line by line slowly. षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः देवत्वदीयमहिमा खलु सर्वजैत्रः. Now again let us sing line by line slowly. षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् षष्ट्या ततो दुहितृभिः सृजतः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः देवत्वदीयमहिमा खलु सर्वजैत्रः. Now let us sing the full sloka slowly.
षष्ट्या ततो दुहितृभिः सृजदः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः. Now again let us repeat the full sloka. षष्ट्या ततो दुहितृभिः सृजदः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः. And now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? षष्ट्या ततो दुहितृभिः सृजदः कुलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितम् अजापयद् इन्द्रमाजौ देवत्वदीयमहिमा खलु सर्वजैत्रः. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द. गुरुवायूरप्पा चरणम्.